इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। भारत दक्षिण कोरिया देशौ ह्यः क्रीडायाः सांस्कृतिक सृजनात्मक उद्योगानां MSME इत्येतेषाम् औद्योगिक सहकार समित्याः स्थापनार्थं च 4 सन्धिपत्रेषु हस्ताक्षरं कृतवन्तौ। नवदिल्ल्यां प्रधानमन्त्रिणा नरेन्द्र मोदिना दक्षिण कोरिया देशस्य राष्ट्रपतिना ली जे मुयंग इत्यनेन सह वार्तानन्तरम् एतानि सन्धिपत्राणि अन्तिमरूपं प्राप्तानि। भारत कोरिया डिजिटल ब्रिज इत्यस्य उद्घाटनेन सह CEPA व्यापार सन्धेः उन्नतीकरणाय संयुक्त घोषणा अपि प्रवर्तिता। प्रधानमन्त्री मोदी अवदत् यत् एतत् सहभागित्वं AI सेमीकंडक्टर्स तांत्रिक क्षेत्रेषु गहन सहयोगेन सह शान्तिं स्थिरतां च प्रवर्धयिष्यति। उभयदेशयोः द्विपक्षीयं व्यापारं 30-उत्तर-2000 यावत् $27 परिमितं बिलियन मिततः $50 बिलियन पर्यन्तं वर्धयितुं लक्ष्यमस्ति। राष्ट्रपतिः ली वर्यः भारतं ग्लोबल साउथ इत्यस्य नेता इति वर्णितवान्। तथा च रक्षायां AI इत्यस्मिन् नौकानिर्माणे च सहयोगं प्रार्थयत्। उभौ नेतारौ पूर्वदेशे शान्तेः महत्त्वम् अपि अधोरेखितवन्तः। निर्वाचन आयोगेन कस्मिन्नपि निर्वाचन क्षेत्रे मतदान समाप्ति पर्यन्तम् 48 होरासु मद्य विक्रये प्रतिबन्धः निर्धारितः अस्ति। यस्मिन् उक्तम् अस्ति यत् अस्मिन् काले भोजनालयेषु, आपणेषु अथवा कस्मिन्नपि सार्वजनिक निजस्थानेषु मद्यस्य विक्रयणं वितरणं वा न भविष्यति। आयोगेन मे मासस्य 4 दिनाङ्के गणनादिवसे अपि मतदान सम्बद्धेषु राज्येषु केन्द्रशासित प्रदेशेषु च शुष्क दिवसः इति घोषितः अस्ति। तथा च व्यक्तिद्वारा मद्यसञ्चयस्य प्रतिबन्धः भविष्यति। अनुज्ञानपत्ररहित परिसरेषु उत्पादकशुल्कनियमाः च कठोरतया प्रवर्तिताः भविष्यन्ति इति सूचितम्। तमिलनाडु राज्ये मुख्य निर्वाचनाधिकारी अर्चना पट्नायकः इत्येषा अद्य सायंकालात् निर्वाचन समाप्ति पर्यन्तं प्रभाविनः 9 नियमान् घोषितवती। येषु सामाजिक माध्यमानां विद्युन्मान सम्प्रेषणस्य सार्वजनिक नाट्य प्रदर्शनानां च माध्यमेन निर्वाचन सम्बद्ध विषय वस्तूनां प्रदर्शने प्रतिबन्धः अपि अन्तर्भवति। बहिः क्षेत्राणां राजनैतिक नेतृभिः पक्ष कार्यकर्तृभिः च अद्य सायं 6 वादने निर्गन्तव्यं। ततः परं स्टार प्रचारकेभ्यः अनुमतिः अपि निषिद्धा भविष्यति। मतदानदिने प्रत्याशिनः केवलम् एकं वाहनं, निर्वाचन प्रतिनिधेः कार्यकर्तॄणां च एकं वाहनं च अनुमन्यते। यत्र रिटर्निंग अधिकारिः इत्यनेन अनुमतिः प्रदस्यते। मतदातॄणां परिवहनार्थं वाहनानाम् उपयोगाय कः अपि प्रत्याशिः तस्य प्रतिनिधिः वा न अनुमन्यते। जम्मू कश्मीरस्य उधमपुर मंडले बस यान दुर्घटनायां न्यूनातिन्यूनं 21 जनाः मृताः, अने च अनेके व्रणिताः अभवन्। रामनगर उधमपुर मार्गे जल्लो ग्रामं निकषा एका दुर्घटना अभवत् इति अधिकारिणः अवदन्। राष्ट्रपतिः द्रौपदी मुर्मू वर्या, प्रधानमन्त्री नरेन्द्र मोदी च अस्यां दुर्घटनायां शोकं प्रकटितवन्तौ। सामाजिक सञ्जालीय सन्देशे अपि तौ व्रणितानां शीघ्र स्वास्थ्य लाभाय प्रार्थितवन्तौ। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रधानमन्त्री साहाय्योद्धार कोषात् मृतकेभ्यः 2 लाख रूप्यकाणां, व्रणितेभ्यः च 50,000 रूप्यकाणां साहाय्यराशिः उद्घोषिता। विभिन्न राजनीतिक दलानां वरिष्ठ नेतारः मतदानपूर्वम् अन्तिमेषु दिनेषु जनसभानां, जनयात्राणां च एकां शृङ्खलाम् आयोजयन्ति। भाजपेति दलस्य नेता केन्द्रीय मन्त्री च JP नड्डा इत्येषः बांकुरा जनपदस्य कोतुलपुर क्षेत्रे एकां जनसभां कुर्वन्ति। दलस्य नेता राजनाथ सिंहः बीरभूम क्षेत्रे एकां निर्वाचन जनसभां सम्बोधितवान्। अपरत्र भाजपा दलस्य राष्ट्रीय
अध्यक्षः नितिन नवीनः इत्यनेन पूर्वी मिदनापुर क्षेत्रे एका जनयात्रा कृता। तृणमूल कांग्रेस इति दलस्य नेता अभिषेक बैनर्जी इत्यसौ बांकुराज जनपदस्य रानीबांध क्षेत्रे एकां जनसभां सम्बोधयति। भारतीय विशिष्ट पहचान प्राधिकरण UIDAI इत्यनेन एका विशिष्ट उपलब्धिः अधिगता अस्ति। अस्य प्रारम्भानन्तरं मासत्रयाभ्यन्तरम् एव 100 संस्थानानि OVSC इति सत्यापन सौविध्यम् अधिगन्तुं स्वकीयं पञ्जीकरणं कृतवन्ति। अनेन सुरक्षितं सहमत्याधिर आधारितं कर्गदरहितं च आधार इत्यस्य सत्यापनं वर्धिष्यते। इलेक्ट्रॉनिक्स सूचना प्रौद्योगिकी मन्त्रालयः प्रावोचत् यत् एतेषु संस्थानेषु सर्वकारीयाः विभागाः, फिनटेक संस्थानानि, शिक्षा क्षेत्राणि, अन्यानि च विविधानि संस्थानानि सम्मिलितानि सन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजस्थानस्य बालोतरास्थे पचपदरा क्षेत्रे देशस्य प्रथमं ग्रीनफील्ड इंटीग्रेटेड रिफाइनरी सह पेट्रो केमिकल कॉम्प्लेक्स इत्येतत् राष्ट्राय समर्पयिष्यति। 9 मिलियन मेट्रिक टन प्रति वर्षस्य क्षमतायाः अस्य रिफाइनरी सह पेट्रोकेमिकल कॉम्प्लेक्स इत्यस्य स्थापना 970 कोटि रूप्यकाणां निवेशने कृता अस्ति। अनया परियोजनया देशस्य ऊर्जा सुरक्षां सुदृढं कर्तुं पेट्रोकेमिकल क्षेत्रे आत्मनिर्भरतां वर्धयितुं औद्योगिक विकासं च वर्धयितुं गतिः प्रदास्यते इत्याशा वर्तते। सर्वकारः प्रोक्तवान् यत् सम्पूर्णे देशे LPG इत्यस्य उपलब्धता स्थिरा वर्तते। सहैव पश्चिमेशिया क्षेत्रेषु प्रवर्तमानेन संकटेन समुत्पन्नानाम् अवरोधानाम् अनन्तरम् अपि वितरकाणां पार्श्वे LPG इत्यस्य अनुलब्धताया कीदृशी अपि सूचना न प्राप्ता। जापानस्य उत्तरतटात् सुदूरं सानरिक इत्येतत् क्षेत्रं निकषा सायं 53:4 7.4 परिमितस्य तीव्रवेगेन भूकम्पः जातः। यस्यानन्तरं जापानस्य ऋतुविज्ञान विभागेन सुनामी इत्यस्य सञ्चेतना प्रवर्तिता इति वार्ताः। धन्यवादाः।